नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम् श्रीगुरुभ्यो नमः। हरिः धन्यवादः। ओम् श्रीगुरुभ्यो नमः। अस्तु, वयं शत्रुप्रत्ययः वयं दृष्टवन्तः। इदानीं वयं शानच् प्रत्ययविषये किञ्चित् जानीमः। शानच् इत्युक्ते शत्रुशानच् द्वयोः समान अर्थत्वेन एव भवति, समान अर्थं भवति। अर्थं किं? यदा कार्यद्वयं समानसमये चलति तदा एतत् प्रत्ययस्य उपयोगं कुर्मः। तादृशं यथा शत्रुप्रत्ययः परस्मैपदी धातूनां सह वयं उपयोगं कर्तुं शक्यते, तादृशमेव शानच् प्रत्ययः आत्मनेपदी धातुना सह शानच् प्रत्ययस्य प्रयोगं भवति। अस्तु, अत्र शानच् प्रत्ययः त्रिषु लिङ्गेषु भवति। शानच् शत्रु समानमेव, धातुः भिन्नः। अस्तु, वन्दते इति अस्ति, वन्दते इति अस्ति, तत्र वन्दते तस्य शानजन्तप्रयोगं कथं भवति? पुल्लिङ्गे वन्दमानः इति, स्त्रीलिङ्गे वन्दमाना, नपुंसकलिङ्गे वन्दमानम् इति भवति। आम्, अभ्यासमपि करणीयम्। एतत् समापयित्वा वयं कुर्मः भगिनि। धन्यवादः। अत्र अस्तु, तद्भवति। अनन्तरं शानच् इति प्रत्ययस्य प्राप्ति कथं भवति इति वयं जानीमः। शानच् तस्य विभज्यं कृत्वा वयं लिखामः चेत् कथं भवति? शकारः इष् अधिकम् आ अधिकं न अधिकं च। अत्र श च द्वयोः तस्य तेषां विहाय किम् अवशिष्टं भवति? आ न, आन इति भवति। तथैव शानच् प्रत्ययस्य प्रत्ययः भवति। अतः एव वन्दमानः, आनः, सर्वत्र आनः, कुत्रचित् मानः इति आगच्छति, कुत्रचित् आनः इति आगच्छति। यदा वयं दृष्टवन्तः वन्दमानः, वर्धमानः, तादृशं लभमानः, तादृशं मानः इति आगच्छति। अतः कुत्रचित् मानः आगच्छति, आनः एव प्रत्ययः भवति, किन्तु तथैव मानः इति केषुचित् शब्देषु वयं दृष्टवन्तः। तत्र कुत्रचित् आनः अस्ति, कुत्रचित् मानः अस्ति। कथं जानीमः कुत्र मानः आगच्छति, कुत्र आनः आगच्छति इति? एकम् उपायं दत्तमस्ति अस्माकं पुस्तके। प्रथमा विभक्ति आत्मनेपदी धातुना तस्य प्रथमा विभक्ति एकवचनं रूपं वयं प्रथमं पश्यामः।
तत्र वन्द् इति धातु अस्ति, तस्य प्रथमाविभक्ति एकवचनरूपं किं भवति? वन्दते इति अस्ति। वन्द् अधिकम् अकारः अधिकं ते, तादृशमस्ति। कम्प्, कम्पते इति अस्ति, तत्रापि भगिनी यः पाठकः भगिनी किं भगिनि? सारी, ओ अहं म्यूट् मध्ये एव। You couldn't listen anything, huh? या ओ आं भगिनी अस्तु अस्तु, अहम् आरम्भं करोमि। यः पाठकः भगिनी शानच् प्रत्यय भगिनी। अस्तु अस्तु, शानच् प्रत्ययः शत्रुप्रत्ययः इव एव भवति, द्वयोः समान अर्थत्वेन भवति। अस्तु, अर्थं समानं, किन्तु शत्रुप्रत्ययः परस्मैपदी धातुना सह वयम् उपयुज्यामः। शानच् प्रत्ययः आत्मनेपदी धातुना सह वयम् एतत् प्रत्ययस्य प्रयोगं कुर्मः। शानच् प्रत्ययः त्रिषु लिङ्गेषु भवति, यथा वन्दते इति आत्मनेपदी रूपं भवति, तस्य शानजन्तप्रयोगं कथं भवति? त्रिषु लिङ्गेषु भवति किल, तस्य पुल्लिङ्गे वन्दमानः इति अस्ति, स्त्रीलिङ्गे वन्दमाना इति, नपुंसकलिङ्गे वन्दमानम् इति भवति। अस्तु वा? इदानीं श्रूयते किल? आं भगिनि। अस्तु, म्यूट् मध्ये एव अस्ति। अस्तु, अत्र शानच् प्रत्ययः इति प्रत्ययस्य तस्य प्राप्तिः कथं भवति इति वयं पश्यामः। अत्र पश्यतु, शानच् प्रत्ययः अस्ति, तस्य शानच् इति तस्य विभज्यं वयं लिखामः चेत् शकारः, आकारः, नकारः, चकारः इति अस्ति। शकारः चकारस्य वयं शकारः चकारः वयं निष्कास्य किम् अवशिष्टं भवति? आन इति अस्ति। आन एव शानच् प्रत्ययस्य शानच् प्रत्ययः भवति। अस्तु वा? किन्तु वयं पश्यामः, कुत्रचित् आन अस्ति, कुत्रचित् मान इति आगच्छति। यथा वयं इदानीमेव वयं दृष्टवन्तः, वन्दमानः इति मान इति आगच्छति, किन्तु शानच् प्रत्ययः तु आन इति अस्ति। अतः वयं कुत्र कथं वयं जानीमः कुत्र मान आगच्छति, कुत्र आन आगच्छति इति? तस्य एक उपायम् अस्माकं पुस्तके दत्तमस्ति। कुत्र मान कुत्र आन भवति इति वयं द्रक्ष्यामः। प्रथमा विभक्ति एकवचनं रूपं वयं पश्यामः। प्रथमा विभक्ति एकवचनरूपम्। अत्र वन्द् इति धातु अस्ति। वन्द् धातोः प्रथमा विभक्ति एकवचनरूपं किं भवति? वन्दते इति अस्ति। अस्तु वा? अत्र वन्द् अधिकम् अकारः अधिकं ते इति भवति। अनन्तरं कम्प् इति धातु अस्ति, कम्पते इति। कम्प् अधिकम् अकारः अधिकं ते इति भवति। अत्र पश्यतु, ते इति वर्णस्य पूर्वं ह्रस्व अकारः भवति। तादृशं भवति चेत् मान इति आगच्छति। अस्तु। अनन्तरं कृ इति धातु अस्ति, तत्र कुरुते इति प्रथमा विभक्ति एकवचनरूपं भवति, कुरुते। अत्र विभज्यं लिखामः चेत् कथं भवति? कुर् अधिकम् उ अधिकं ते इति किल?
ज्ञा इति धातुः अस्ति तत्र जानीते इति प्रथमा विभक्ति एकवचनरूपं भवति तत्र जान् अधिकम् ई अधिकं ते अत्र पश्यतु ते इति वर्णस्य पूर्वं किं भवति ह्रस्व अकारः न आगच्छति तादृशं भवति चेत् आन एव भवति अस्तु इतोपि एकं उपायं तत्र दत्तमस्ति यत् अत्र प्रथमा विभक्ति बहुवचनरूपं वयं पश्यामः अस्तु तादृशं पश्यामः चेत् वन्दन्ते इति आगच्छति वन्दधातोः वन्दन्ते इति बहुवचनरूपं भवति वन्दन्ते वन्द् अधिकम् अन्ते इति आगच्छति किल तादृशम् अन्ते नकारः सहितम् अन्ते इति भवति चेत् मान इति आगच्छति तस्य रूपमपि वयम् अत्र सम्यक्तया वयं प्राप्तुं शक्नुमः अत्र पश्यतु वन्द् अस्ति अकारः अत्र आगच्छतु वन्द इति अस्ति अन्ते अस्ति किल तत् त्यजामः तत्र किं कुर्मः मान इति आगच्छति वन्द् वन्द अधिकं मान वन्दमान इति रूपं भवति तादृशं वर्धन्ते इति बहुवचनरूपम् अस्ति तत्र वर्ध अधिकम् अन्ते अन्ते इति वर्ध अधिकम् अन्ते इति भवति चेत् कथं भवति वर्धमानः वर्ध अधिकं मान तादृशम् अस्तु कृ धातु तस्य बहुवचनरूपं कृ धातु प्रथमपुरुष कथं भवति कुरुते कुर्वाते कुर्वते अत्र कुर्वते इति बहुवचनरूपं भवति कुर्व अधिकम् अते इति आगच्छति अते इति भवति नकारः न भवति तत्र अतः कुर्वाणः आन इति कुर्वाणः इति आगच्छति अस्तु तादृशम् अधीयते इति अस्ति अधीय अधिकम् अते एव भवति अन्ते इति न भवति तत्र नकारः न अस्ति अतः अधीय आन अधीयान अधीयान तादृशं रूपं भवति अस्तु वा अस्तु एतत् रूपं कथं भवति केचन रूपाणि वयं पश्यामः अत्र पश्यतु वन्दते एकवचनरूपं बहुवचनं वन्दन्ते इति अस्ति शानच् मान इति आगच्छति वन्दमानः कथम् अत्र ते अस्ति तस्य पूर्वं ह्रस्व अकारः तादृशं नो चेत् अत्रापि वयं द्रष्टुं शक्नुमः ते अस्ति अत्र नकारः आगच्छति अत्र बहुवचनरूपे नकारः अस्ति अतः वन्दमानः इति कंपते इति अस्ति कंपन्ते इति बहुवचनरूपम् एकवचनरूपं कंपते बहुवचनं कंपन्ते अत्रापि ते तस्मात् पूर्वं किं भवति ह्रस्व अकारः भवति अत्रापि ते अस्ति तस्मात् पूर्वं किं भवति नकारः आगच्छति अतः कंपमानः इति भवति लभते लभन्ते इति बहुवचनरूपं लभमानः इति याचते याचन्ते याचमानः इति रूपं भवति बुध्यते बुध्यन्ते बुध्यमानः इति रूपं भवति अस्तु वा एतद् भवति शानचन्तरूपम् अत्र आन एकवचनं बहुवचनम् एकवचनरूपे चिनुते इति अस्ति बहुवचने चिन्वते इति भवति शानजन्तरूपं कथं भवति चिन्वानः इति अत्र पश्यतु बहुवचनरूपं चिन्वते अते इति अस्ति तत् तस्य स्थाने वयं किं कुर्मः आन इति तत्र
लिखामः तत्र चिन्वानः इति भवति अस्तु वा भुङ्क्ते तस्य बहुवचनरूपं किं भवति भुञ्जते इति भुञ्जते अत्र अते इति अस्ति अन्ते अतः अते इति तस्य स्थाने किं कुर्मः आन इति योजयामः भुञ्जानः इति भवति क्रीणीते एकवचनरूपं भवति क्रीणते इति बहुवचनरूपं भवति अतः शानजन्तरूपं कथं भवति क्रीण् अते अस्ति अते स्थाने आन इति क्रीणानः इति भवति अस्तु वा प्रयुङ्क्ते बहुवचनरूपं प्रयुञ्जते शानजन्तरूपं कथं भवति प्रयुञ्जानः इति शेते इति एकवचनं बहुवचनं शेरते इति अस्ति किन्तु शानजन्तरूपं शयानः एतत् किञ्चित् विशेषपदमस्ति शेरते शेरमानः शेरानः इति न भवति शयानः इति भवति अस्तु पद्मा भगिनी वदतु भगिनी சின்னுத்தே சின்வத்தேன்னு வந்திருக்கு எப்படி அது வா வந்திருக்கு மற்றது எல்லாத்துலயும் மூணாவது அக்ஷரம் இஞ்சி வந்திருக்கு धातु अस्ति तस्य आत्मनेपदी प्रथमाविभक्तिरूपं कथं भवति प्रथमाविभक्ति प्रथमपुरुषरूपं कथं भवति चिनुते जानन्ति वा चिनुते चिन्वेते चिन्वते इति भवति प्रथमपुरुषः रूपाणि किं भवति इति वयं पश्यामः पुरियर्दा so what we should do is what is the roopam you should know the roopam only then it will be easy for you to get this roopam to get this shanajanta roopam only when you know these roopam you can do this okay like I said okay so chinute चिन्वेते चिन्वते अत्र चिन्वते इति बहुवचन रूपम् अस्ति so if this is the bahuvachana roopam from this you can get the shanajanta roopam like chinva is come then instead of te I will put ana so it will become chinvanah okay understood bhagini இந்த அதான் இந்த சின்வத்தே வந்துருச்சுன்னா அடுத்தது போட்டுடலாம் அந்த சின்வத்தே எப்படி வருது பா எப்படி வருதுன்னு கேக்குறீங்களா அதாவது இதுல இக்கு வந்தா இஞ்சி வந்து இப்படி பிரிச்சுங்க இன் பிளஸ் ஊ பிளஸ் வந்து எப்பயுமே வா தான ரீப்ளேஸ் பண்ணும் அதாவது அந்த யாந்தா வந்தா என் சென்று Bhagini, please do not get into any sandhis here. Sandhi varadinga. Don't get into any sandhis. No, this is the roopam. That's it. Know this much that this is the roopam. Atmanepadi roopam katham bhavati etadashameva bhavati. Kru dhatoh roopam katham bhavati kurute kurvate kurve kurvate. Okay, tadrishameva bhavati. So okay that roopam you cannot change. If I give you say for example this vandate vand dhatu what is the prathama purusha roopam vandate vandete vandante so that is the roopam okay there is no sandhi nothing please do not confuse yourselves okay so this by practice you will get to know what is the roopam of bahuvachana okay this by practice you will get by now when we start practicing the shanajanta roopam you will know this very easily okay we will see how it is used in all the three lingams okay
शानच् प्रत्ययः त्रिषु लिङ्गेषु भवति. We saw this. पुल्लिङ्गे वन्दमानः, स्त्रीलिङ्गे वन्दमाना, नपुंसकलिङ्गे वन्दमानम्. So all the derivations will be like Rama Shabda. For vandamanah, for pullinga it will be Rama Shabdavat. For strilinga it will be Lata Shabdavat. For napunsakalinga it will be like Phala Shabdavat. Okay, so it's very easy. Declension is very easy. So like Ramah, Ramah, Ramo, Ramaha, Tadrishameva, Vandamanah, Vandamanau, Vandamanaha, Tadrishameva bhavati. Okay, and this one is like Lata Shabdam. Lata, Late, Lataha, Vandamana, Vandamani, Vandamanaha, Tadrishameva. Phalam, Phalam, Phale, Phalani, Vandamanam, Vandamane, Vandamanani, Tadrishameva bhavati. Astu va? So Kamp iti asti, Kampate. Tatra Kampamanah, Kampamana, Kampamanam iti asti. Labhate, Labhamanah, Labhamana, Labhamanam iti bhavati. Yachate, Yachamanah, Yachamana, Yachamanam iti asti. Astu va? अत्र पुस्तके केचन धातवः दीयमस्ति. तत्र कुत्र अस्ति? इदानीं भवन्तः एव वदन्तु. अस्तु, अत्र सः इति धातु अस्ति. तस्य एकवचनं बहुवचनं शानजन्तरूपं वदन्तु. सः, सः, सहते इति एकवचनरूपम् अस्ति किल. सः धातोः सहते. बहुवचनरूपं सहन्ते. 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 शानजन्तरूपं कथं भवति? सहमानः. सम्यक् सम्यक्, सहमानः इति. अस्तु, भाष् इति धातु अस्ति. तस्य कथं भवति रूपं? रूपाणि कथं भवति? भाषते, भाषते. बहुवचनरूपं भाषन्ते, भाषन्ते. शानजन्तरूपं भाषन्तमानः, भाषमानः. भाषमानः. अत्र अहम् एकमपि कुत्रचित् वयं द्रष्टुं शक्नुमः. नकारः अस्ति, कुत्रचित् नकारः अस्ति. कुर्वाणः इति अस्ति. आन ओन्ली वी join, but the result is कुर्वाणः. So नकारस्य नकारः भवति. अस्तु वा? That is called natvam. Okay, so that is called natvam. So when do we get this natvam? I'll just give you a brief idea. If you can, just use it. Okay, so when do you get this natvam? Say for example, the main condition is before nakarah रेफः वा षकारः भवनीयम्. एकनिमिषम्. अत्र नकारः अस्ति. नकारस्य पूर्वं किं भवनीयं? रेफः, रकारः, नो चेत् षकारः. अस्तु वा? ओ सारी, षकारः. रेफः वा षकारः भवति चेत् नकारस्य नकारः भवति. Okay, clear? If you have a repaha or a shakaraha before nakaraha, the nakaraha will change to nakaraha. Okay, you can also have some
that is some varnaha Abhyay in between Avyadayaka this. varna. In between this. So what are Nakara. those? So you can have swara. Okay, you can have swaraha. It can be a I, e. Okay, any swara, or it can be ha ya va ra. Okay, where is my mouse? Ka varga and then pa varga. Ama. Either you can have ha or ya, va or ra. So it can be swara or it can be ha ya va ra, or it can be ka varga or it can be pa varga. Pa varga, I'm telling varga, not ka or pa. I'm telling ka varga, pa varga, or it can be an anuswaraha. Okay, it can be an anuswaraha. If these letters are there in between the rakara and rasha and na, then it will change to nakara. That is called natvam. This is just for your brief understanding, because in many places we see that eraser is there. Okay, I will Like erase it. Harina, Guruna, Ah. Raguna, something like that. So here if you see the kurvanaha is there. In many places you will see that nakaraha will come. Okay. So we need to know when to put that nakaraha, when not to be. So spelling mistakes will not come. That is why I am telling this. Say for example we have this kurvanaha, no? We have kurvanaha is there. So here you see ku, then you have rakara, repha, isn't it? Then what do you have? Something, and then this has become na is there in the last. Na. So that na is there. So here what is there? Kur is there, then vakaraha is there, then a is there. Okay. So here you see between the repha and the nakara you have vakara. I told you ha ya va ra is acceptable, swara is acceptable. So because these are all acceptable varnas, so nakara will become nakara. Okay va? So this you just keep in mind. Okay. So that is what. Okay. What were we doing? I just went off the line. Yeah, I was asking you about some. Okay. In this, in your textbook, there are few words which are given. Chinute is given. Okay. Chinute prathama vibhakti asti. Chinvate iti बहुवचन रूपम अस्ति. तस्य शानजन्त रूपं किं भवति? चिन्वाणः चिन्वानः. न आगच्छति किल. देयर इज नो नकारः, ओनली नकारः. चिन्वानः. ओके. नेक्स्ट दे हैव गिवन अधीते अधीयते इति. अधीते एकवचन रूपं, बहुवचन रूपं अधीयते इति. अहमपि केचन. So it will become adhiyanah. अनन्तरं क्रीणीते इति एकवचनरूपम् अस्ति. बहुवचने क्रीणते इति अस्ति. What will be the shanajanta roopam? क्रीवाणः क्रीणते बहुवचन रूपम् अस्ति. क्रीणते इति बहुवचन रूपम्. क्रीणवाणः क्रीणानः इति. क्रीणानः. Okay, one more we'll do. तनुते इति अस्ति. तन्वते इति बहुवचन रूपम् अस्ति. तन्वाणः तन्वानः. अस्तु, सम्यक्. ओके. केचन शेरते शयानः. शेते शेरते शयानः एव. अस्तु. ओके. Here we will see some examples. So here
तत्र वन्दमानः भक्तः एव श्रीकरः. अत्र वन्दमानः इति अस्ति, भक्तः विशेषणरूपेण एव भवति इति वयं जानीमः. भक्तः अत्र प्रथमा विभक्ति, वन्दते वचनं किम्? एकवचनम्. एकवचनरूपं. वन्दमानः तस्य वन्दते इति भवति किल. ओके. याचमानाः भिक्षुकाः दैन्यं प्रदर्शयन्ति. अत्र भिक्षुकाः इति प्रथमा विभक्ति बहुवचनरूपम् अस्ति. अतः एव याचमानः भिक्षुका पुल्लिङ्गं वा नपुंसकलिङ्गं वा? लिङ्गं किम्? पुल्लिङ्गं. रामशब्दवत्, रामः रामौ रामाः तादृशमेव. याचमानः याचमानौ याचमानाः इति. अस्तु. पचमाना पाचिका पाकशालां स्वच्छं स्थापयति. स्त्रीलिङ्गं एकवचनं. पाचिका अस्ति, पचमाना. अस्तु. अत्र पश्यतु, पचति इति पच् धातुः उभयपदी भवति किल. पच् धातु उभयपदी भवति. पचति इति पचन् इति वयं पठितवन्तः शत्रुप्रत्ययमध्ये किल. पचन्, पचन्त्या, अम्ब तादृशं वयं पठितवन्तः. अत्र पचमाना इति शानजन्तप्रयोगे अपि आगच्छति. पचते इति आत्मनेपदी रूपमपि भवति तस्य. ओके. सो वाट् वी नीड् टु अण्डर्स्टाण्ड् इस् शानजन्तप्रयोगं विल् बी फार् Atmanepadi and Ubhayapadi. In Ubhayapadi, which in the Atmanepadi form, if it is in the Atmanepadi form, that will be used. Okay. Bhunjanaha bhaginyaha madhuram na svikurvanti. Atra kim bhavati? Bhunjanaha स्त्रीलिंग बहुवचन रूपं भवति. भुञ्जाना, भुञ्जाने, भुञ्जानाः. लता, लते, लताः. ओके. आत्मनेपदी कथं भवति भगिनी? किं भगिनी? भुञ्जन्ते वा आत्मनेपदी बहुवचने? भुङ्क्ते. भुङ्क्ते एकवचनरूपं. भुङ्क्ते. भगिन्यः इति बहुवचनरूपं. बहुवचनमस्ति. तदेव भुञ्जानाः. लता, लते, लताः. तद् भुञ्जानाः. भुञ्जाना, भुञ्जाने. नदी शब्दवत्. भगिनी, भगिन्यौ, भगिन्यः. भगिनी इति नदी शब्दवत्. भगिनी नदी शब्दवत्. किन्तु भुञ्जाना इति लता शब्दवत्. अस्तु. कार्यम् आरभमाणा शीला देवं प्रार्थितवती. अत्र पश्यतु, आरभमाणा इति अस्ति. स्त्रीलिङ्गम् एकवचनं, कार्यं नपुंसकलिङ्गं. शीला, शीला வந்து स्त्रीलिङ्गम्. आरभमाणा शीला एकवचनमेव. स्त्रीलिङ्गम् एकवचनरूपम् आरभमाणा. अत्र पश्यतु, नकारः आगच्छति, न भवति किल. न अस्ति. कथं रेफः अस्ति अत्र, रकारः नकारः, तेषां मध्ये किं भवति? भ इति प वर्गे अस्ति. प फ ब भ. म अपि प वर्गे एव आगच्छति. आ इति स्वरः भवति. अतः नकारस्य नकारः भवति. ओके.
आरभमाणा शीला देवं प्रार्थितवती इति। पालयमानं मित्रं शीघ्रं धावति। पालयमानं मित्रं नपुंसकलिङ्गम् एकवचनरूपम् अस्तु। पालयमानं मित्रम् अस्तु। शोभमानानि भवनानि जनेषु आनन्दं जनयति। नपुंसकलिङ्गं बहुवचनं। नपुंसकलिङ्गं बहुवचनरूपम् अस्ति अस्तु। सम्यक्। एकम् अभ्यासं कुर्मः। डैश् कन्या मौनम् आश्रितवती लज्जते इति अस्ति। लज्जते लज्जमाना कन्या मौनम् आश्रितवती। कथं? कन्या इति स्त्रीलिङ्गरूपम् अस्ति, अतः लज्जमाना इति भवति। माना इति कथं भवति? लज्जते अकारः अस्ति, लज्जते लज्जन्ते नकारः अस्ति, अतः माना लज्जमाना इति भवति। अनन्तरं कष्टानि डैश् सा प्रबुद्धा जाता। सहते इति अस्ति। सहमानानि किं भवति? उत्तरं ददातु। कष्टानि सहमानानि जाता। का सहति? सा सहति। का सहति? कष्टं सहति वा? सा एव सहति। सहमाना कष्टानि सहमाना सा प्रबुद्धा जाता अस्तु वा? अनन्तरं अस्तु। त्वरते डैश् विकासः उपनेत्रेण विना कार्यालयं गतवान्। त्वरते। Here that rule applies, I think so. You should know that makaraka, akaraka. वरमाणः विकासः। वरमाणः विकासः उपनेत्रेण विना कार्यालयं। त्वरमाणः नकारः आगच्छति। कथं नकारः? निमित्तं रेफः, मध्ये मकारः, आकारः। पवर्ग ओके, जस्ट नकार रेफः अस्ति। रेफः एव निमित्तमस्ति। निमित्तस्य अनन्तरं किं भवति? पवर्ग पावर्गस्य मकारः स्वरः आकारः। करेक्ट्। अतः नकारस्य नकारः भवति। अनन्तरं डैश् वृद्धः काफी पानीयं पातुम् इच्छति। जृम्भमाणः सम्यक् सम्यक्। जृम्भमाणः। अत्रापि पश्यतु नकारः अस्ति। अत्र ऋ इति अस्ति। ऋ अपि रेफ मध्ये एव भवति, अतः ऋ। तस्य अनन्तरं मकारः, भकारः, मकारः, आकारः, एते सर्वं पावर्गस्य। अतः एव नकारस्य नकारः अस्तु वा? धेनोः पादाः डैश् सन्ति कम्पन्ते। कम्पमानाः पादाः कम्पमानाः। अनन्तरं डैश् भिक्षुकस्य देवालयस्य पुरतः उपविष्टवत्यः। याच्यमानः
मानाः याचमानाः भिक्षुक्यः याचमानाः कथं भिक्षुक्यः इति भिक्षुक्यः बहुवचनरूपं स्त्रीलिङ्गरूपं बहुवचनरूपम् अस्ति अतः भिक्षुकी तस्य भिक्षुकी भिक्षुक्यः बहुवचनं भिक्षुक्यः याचमानाः अस्तु वा डैश् मित्रं माम् आहूतवत् मोदते इति अस्ति मोदमानं मोदमानं मित्रं बहु सम्यक् मोदमानं मित्रं माम् आहूतवत् अस्तु अद्य अहं सन्धि न आरम्भं करोमि विसर्गसन्धिना आरम्भं करोमि अस्तु वा I want to give you this one class I will give you okay भगिनी त्वरत् अर्थं किं भगिनी द्वितीयवाक्यम् अर्थं అవసరమా పోగొడదు ओके अस्तु today my system is giving lot of problems I don't know why okay so so what I was saying today I am not going to start visarga sandhi okay next class we will start so what we'll do is this now whatever time you have you practice the vyanjana sandhi properly okay then we will go to the visarga sandhi today we will start with the other topic okay we will start with anvaya rachana okay we will learn अभ्यासः चर्चां कुर्मः इति भवती उक्तवती इदानीं करोमि वा अस्तु अस्तु एकनिमिषम् अहं शेर् करोमि अन्वयः समापयित्वा वयं कुर्मः भगिनि अस्तु वा एतदपि बहु अस्तु भगिनि धन्यवादः अस्तु अत्र अन्यविषयमध्ये वयम् अन्वयरचनां कुर्मः अस्तु अन्वयरचनां विषये वयं परिचयस्तरे एव वयं पठितवन्तः किन्तु इदानीं किञ्चित् विस्तरेण वयं जानीमः अत्र पश्यतु रामः विद्यालयं गच्छति इति अस्ति संस्कृते पदानां क्रमः तस्य महत्त्वं नास्ति रामः विद्यालयं गच्छति विद्यालयं रामः गच्छति गच्छति विद्यालयं रामः रामः गच्छति विद्यालयं वाट् एवर् आर्डर् केनापि क्रमः भवतु तस्य अर्थस्य किमपि भेदं नास्ति यत्किमपि क्रमः भवतु अर्थसमानमेव भवति समान अर्थमेव बोधयति अस्तु वा अतः अत्र किं कुर्मः अस्तु किन्तु तथापि वयम् अन्वयं कुर्मः किल why should we do अन्वयं what is the need of what is अन्वयः you are changing the poetical order to the prose order but why do we actually need if it is going to convey the same meaning ramah vidyalayam gacchati vidyayam ramah gacchati gacchati all are going to mean the same then what is the need for us to do this why should we do it is not going to change the meaning isn't it so why should we do we are making in proper arrangements and then to understand the meaning one is when you put it in the right order it becomes much more easier for us to understand isn't it more than this poetical form I think this gadya rupena bhavati chet it is much more easy okay that is one thing moreover for small sentences it is okay but when it comes to very long sentences and all I think it would be better if we
convert it to this form so that it becomes easy for us to understand, right? We are seeing so many shlokas. In the shlokas, the order is completely jumbled up, but obviously meaning is the same, but it becomes difficult for us to actually get that meaning easily. So what we do, we change it to this prose order form so that we can understand it better. Okay, now there is a reason behind why in Sanskritam this is a very beautiful feature of Sanskritam. So why does it not change? Why does the meaning not change? In English I cannot do that. In other languages I am unable to do. But here I am able to do. What is the reason for that? It is because these these vakyams are all, see here, it is because of the karakam, kriyanvayi karakam, because they are all related to the kriya padam with the karakam. Okay, that is why it makes sense. Okay, so kriyanvayi karakam. So what is karakam? Kriyanvayi. What do you mean by that? Atra kriya eva pradhanam asti. So kriya eva pradhanam asti. Whatever sentence you take, the first thing that you will identify is the kriya padam. So kriya pradhanam asti. But what is the relationship of the other words with the kriya? That is called as the karakam. How is it related? Now if I say gacchati, now then you have this akanksha in your mind. Kaha gacchati, kam gacchati, kutra gacchati, kena gacchati, kena saha gacchati. So many questions come up in your mind. Okay, this is called akanksha. Okay, that is why we call the Anvaya Rachana that we are going to learn, it is called as the Akanksha Kramena Anvaya Rachana Bhavati. So here, Karakanvita Kriya Vakyam iti uchyati. So what is Vakyam? What is sentence? It is nothing but Kriyaya saha sambandhaha yasya asti tat karakam bhavati. Karakena kriya bhavati chet tat bhavati vakyam. So, how the kriya and the karakam are related? Only a sentence can have only gacchati? No, it doesn't make sense. You need to have the other things also. So, that is why karakanvita with the karaka. Karakas included kriya. Included with the kriya is called as the sentence. Okay. Okay. These are all not required for your this one, just for your information. Okay, so next, so we'll just see a very brief explanation of the karakas. What is karaka? So in karakas, this is the kriya. Kriya is related to the karakas. Okay, so this kriya is related to the karakas, and we have 6 karakas. We have 6 karakas. So what are those? First one is karta. There is the kriya, okay, the action. Karta, the one who is doing the action. Yaha karoti, saha karta. Okay. Anantaram karma. Karta karakaha, karma karakaha. Karma ityukte, on what it is being done. Okay, balakah pustakam pathati. Balakah pathati. But what is he reading? So the action is being done on the karma. So that is karma. So again, this is again related to the kriya. Okay. Similarly, karanam. Karanam is the instrument. If I am using something, okay. Rama lekhanya likhati. So what does it mean? She is writing with the pen. So for writing, she is using a pen, right? So that is karanam. Again, this is related to kriya. Then we have the sampradhanam.
सम्प्रदानम् इत्युक्ते यत्र the recipient of the if somebody is giving something, the one who is receiving it, that is the sampradana kriya. Okay, we know that रामः सीतायै चूडामणिं ददाति, सीतायै पुष्पाणि ददाति. So he is giving something to her. So the person who is receiving it, Ramah is giving, person who is receiving it is Sita. So she gets the Sampradana Karakam. So that is the Sampradana Karakam. That's the fourth Vibhakti that we see. Apadanam is the where you give the person who is giving, right? Or separation, sorry. Usually apadanam is separation. यत्र विभागः भवति तद् भवति अपादानम्. अनन्तरम् अधिकरणम्. अधिकरणम् is usually the location, isn't it? The place, the locative, that is what is adhikaranam. Where it is happening, that place, that is adhikaranam. So that is what is also related to kriya. So kriyaya saha कारकाणां सम्बन्धः भवति. क्रियाया सह कारकाणां सम्बन्धः भवति. We need to understand this. That is, from the karaka you get the vibhaktis. प्रथमा विभक्ति, द्वितीया विभक्ति, तृतीया विभक्ति, चतुर्थी विभक्ति, पंचमी विभक्ति, सप्तमी विभक्ति. Oh my God. Power is gone. Okay. My system keeps working, it is okay. Otherwise we'll have to continue in the next class only. So we'll continue as long as my system is working. Oh my God, it's creating a lot of problems. Okay, stop it please. Okay. Anantaram अन्वयरचना. रामः विद्यालयं गच्छति. So in Siksha level we will be seeing mainly the अन्वयरचना. अन्वयरचना इत्युक्ते किम्? Arranging in order. No. That is अन्वय. अन्वयरचना इत्युक्ते आकाङ्क्षाक्रमेण वयं प्रश्न वाक्यं वयं कुर्मः. Okay, and then we get the answer for that. So for that, the first thing that we do is, what is the kriya? So we will first identify the kriya. So it is kriya. Here the kriya is what? Gacchati. So gacchati is there. Now when gacchati comes, obviously the next question will be, who went, isn't it? Kaha gacchati. That's the next question. So we will ask question. Kaha gacchati? Ramaha gacchati. So because Ramaha is doing the work, so he is the karta. Okay. So we have identified the karta now. Kaha gacchati? Ramaha. Karta we have identified. Next. Kam gacchati? Vidyalayam gacchati. Vidyalayam karma padam bhavati. Okay, so he is going. Where is he going? To the Vidyalayam. So it is the karma padam. Okay. Here you might have the doubt, why kam gacchati? Why shouldn't I ask kutra gacchati? You can obviously, absolutely you can
write kutra gachati. Because Vidyalayam is in Dvitiya Vibhakti, so I am asking the kam gachati over here. You can use it kutra gachati, but the answer will be Vidyalayam only and not Vidyalaye. So that you must remember. So that is the karma padam. Karma padam is always in the Dvitiya Vibhakti, isn't it? So this is how it will be. So we'll take one more example. One of you can say the Anvaya Rachana. Okay. So this part, Anvaya Rachana, is the most important part in Siksha right now. Okay. So Saha Vrikshau Pashyati. Who will tell? क्रियापदं पश्यति Who is tell? Who will tell? One. Kodai Bhagini vadatu. Prathama भगिनि Kriyapadam. क्रियापदं पश्यति Pashyati. Kriya Pashyati iti. हा, Anantaram हा. सः पश्यति सः पश्यति सेकेण्ड् tat kim bhavati? Karta bhavati. कर्ता Karta bhavati. Kah pashyati? Sah pashyati. Tas karta. Anantaram कं पश्यति na bhagini. Atra kim bhavati? न Vrikshau iti asti kila. द्विवचन द्वितीया विभक्ति कौ कौ आम् कौ पश्यति Kau pashyati. Vrikshau pashyati. Karma. Okay. Vrikshah, vrikshau, vrikshaha, vriksham, vrikshau, vrikshaha. Vrikshan, isn't it? So, vrikshau eva dvitiya vibhakti madhye api vrikshau iti asti. Kau pashyati vrikshau karma padam. Astu. Samyak. Anantaram. धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् गंगातीरे ददाति. अत्र क्रियापदं वदतु. ददाति ददाति इति क्रियापदम्. अनन्तरं कर्ता किं? कथं वयं जानीमः? धनिकः कः ददाति प्रश्नं करणीयं. कः कः ददाति? ददाति धनिकः ददाति. अतः कर्ता अस्ति धनिकः. अनन्तरं वयं किं कुर्मः? कर्मपदं किं? कं धेनुं कं ददाति न. प्रश्नं कं ददाति न भगिनि. कुत्र ददाति कां कां ददाति. धेनु इति स्त्रीलिङ्गपदमस्ति. धेनु अतः स्त्रीलिङ्गपदं कां ददाति. ददाति. अस्तु वा? कां ददाति. ओहो, अत्र मिस्टेक् अस्ति. कुत्र गच्छति मम? अस्तु, एकनिमिषम्. अत्र काम् इति. कां ददाति धेनु. अस्तु. कः ददाति? धनिकः. कां ददाति? धेनु. तत् कर्मपदम्. अनन्तरं किम् अस्ति? हस्तेन इति अस्ति. हस्तेन इति अस्ति. अतः तत्र प्रश्नं कथं भवति? केन ददाति केन ददाति? हस्तेन ददाति. अस्तु. अनन्तरं निर्धनाय इति अस्ति. कथं वयं प्रश्नं कुर्मः? कस्मै ददाति? निर्धनाय ददाति इति. अनन्तरं गोष्ठात् इति अस्ति. कस्मात् ददाति. गोष्ठात् ददाति. अनन्तरं गङ्गातीरे इति अस्ति.
कुत्र कुत्र ददाति कुत्र ददाति गङ्गातीरे ददाति सम्यक् बहु सम्यक् अनन्तरम् उत्तमः बालकः बहुमूल्यां लेखनीं क्रीतवान् अत्र पश्यतु म्यूट् करोतु अत्र पश्यतु उत्तमः बालकः बहुमूल्यां लेखनीं क्रीतवान् इति अस्ति अत्र बालकः तु अस्ति किन्तु अत्र उत्तमः अस्ति उत्तमः किं भवति विशेषणं भवति विशेषणं भवति अतः तस्य प्रश्नं कथं कुर्मः कीदृशः पुल्लिङ्गं भवति चेत् कीदृशः स्त्रीलिङ्गं भवति चेत् कीदृशी इति अस्ति नपुंसकलिङ्गं भवति चेत् कीदृशम् इति भवनीयम् अस्तु इदानीं वयं पश्यामः अत्रापि क्रियापदं किं क्रीतवान् इति क्रियापदं क्रीतवान् अनन्तरं कर्ता कथं वयं कः क्रीतवान् सम्यक् कः क्रीतवान् बालकः कर्ता अस्ति अनन्तरं उत्तमः कीदृशः बालकः अत्र उत्तमः अत्र विशेषणपदमस्ति ओके अनन्तरं लेखनी कथं वयं तस्य क्रीतवान् सम्यक् कां क्रीतवान् लेखनीं क्रीतवान् एतदेव कर्मपदं भवति लेखनीम् इति कर्मपदं भवति किन्तु कीदृशीं लेखनीं क्रीतवान् बहुमूल्यां कीदृशीं लेखनीं बहुमूल्याम् अस्तु वा अनन्तरम् अत्र पठित्वा इति अस्ति पठित्वा इति किं भवति त्वान्तरूपं भवति प्रत्ययम् अव्यय सो तस्य वयं कथं प्रश्नं कुर्मः कथम् इति पश्यामः क्रियापदं किम् अगच्छत् क्रिया अगच्छत् कः अगच्छत् बालकः अगच्छत् कर्ता भवति अनन्तरं विद्यालयं कम् अगच्छत् विद्यालयं कर्मपदमस्ति किल ओके so now we have got the karta the karma now the other words शीघ्रम् इति अस्ति ओके शीघ्रं विद्यालयम् अगच्छत् कीदृशं विद्यालयम् अगच्छत् न शीघ्रं विद्यालयं this is शीघ्रम् is what it is an शीघ्रम् is an adverb शीघ्रम् is an adverb it is not an adjective if it was an adjective you can ask कीदृशः कीदृशी कीदृशं तादृशं किन्तु शीघ्रम् is not adjective it is an adverb is called kriya visheshanam astu so how do we ask that katham agachat because it is related directly to the kriya padam so katham agachat शीघ्रम् agachat tadrisham astu katham agachat शीघ्रं clear is this clear next now शीघ्रम् is done now pathitva शीघ्रं so pathitva so when this type of pathitva tvanta pratyaya comes so how should we ask kim krutva that should be the question okay so it will be kim krutva agachat pathitva agachat okay so what did he do and then go so kim krutva agachat pathitva
Now, what did he do? Kam patitva. Patham is there, no? Kam patitva. Patham patitva. Is this clear? Patham patitva. Now, when we are doing the Anvaya Rachana, Kechana Sopanani Santi. We have to adhere to this. Okay? When we are doing this, we have to adhere to this. So, Pada Vibhagaha, the first step. These few of the steps we have already done. Pada Vibhagaha, even Vakya Vishlešanam we have done. Pratipadarthaha, Anvayaha, Tatparyam. These steps we have done. Few to be included this time. So, Pada Vibhagaha. Pada Vibhagaha. What do you mean by Pada Vibhagaha? Padanam prathak prathak. Separating the words. Prathak prathak vayam lekhaniyam. Anantaram Sandhi. So, you have to identify the Sandhi and write down the Sandhi. What is the Sandhi? Okay. Next, you have the Vakya Vishlešanam. Vakya Vishlešanam ityukte. What are all the Kriya Padam and then Pratama Vibhakti, what are all the words we have to collect it. Kriya Padam, Nama Padam, Kriya Padasya, Nama Padasya va vayam tesham vibhakti nam kim asti tesham vayam eka abhignanam kurmah. Tatra anvayartha pratipadartha. Tesham kim, what is anvayartha pratipadartha? On separating each word, that Pada Vibhag words, we have to exactly tell the meanings of those things. Very good, very good. Every words. Ekaika shabdasya artham lekhaniyam tatra. Anantaram anvaya rachana yad vayam krutavantaha. Kriyeya saha padasya sambandhaha karakam kim iti ज्ञानार्थं प्रश्नवाक्यं निर्माणं कृत्वा तेषाम् उत्तरं जानीमः. तदेव अन्वयरचना. अनन्तरम् अन्वयः क्रमेण वयं लिखामः. प्रोस् आर्डर् मध्ये लिखामः. गद्यरूपेण लिखामः चेत् अन्वयः भवति. अनन्तरं तात्पर्यं. तात्पर्यम् इत्युक्ते the gist of the shloka means whatever what we have understand in that even explanation or something like proper explanation of the shloka that we have. There is something called as the samanya artham, okay, which usually comes here in the maybe after the third step or so, samanya artha, where you just write what is the outline of that. Okay, but I am not including that. It's okay. These we should do. Tatparyam. Then you have the Vyakranamshaha. Vyakranamshaha ityukte for each words, what are the lingam, vachanam, Vyakarna. We have to separate it each word. If it is a dhatu means Balakaha iti asti chet katham lekhaniyam akaranta pullinga ekavachana rupam. Kath. Akaranta pullinga ekavachana प्रथमा विभक्ति एकवचन रूपम तादृशं वयं लेखनीयम्. अस्तु, तद्भवति व्याकरणांश. So all these steps you will have to follow when we are doing the anvayaha. Okay, so is it clear? Okay, everyone, Kode Bhagni, Padma Bhagni. Okay. So shall we discuss the paper? Abhyasa. Okay, we'll discuss the Abhyasa. Okay, let's discuss this paper. First one, Sandhi. So I hope you all have done this, right? So take out your answers. We will. So tell me, do the Sandhi. Prak adhikam eva. Prag eva. Jashtvam. Jashtvam. Samyak.
त्वक् अधिकं मोचनम् त्वग्मोचनं तदपि जष्ट्व न अनुनासिका सन्धिं कृत्वा वदतु सन्धि किम् अनुनासिकसन्धि अनुनासिकसन्धि त्वङ्मोचनम् त्वं मोचनम् अनुनासिकसन्धि आत्मजम् अधिकं वन्दे अनुस्वार आत्मजं वन्दे अनुस्वार अनुस्वारसन्धि सम्यक् षट् अधिकम् आननः जस्त्वं षण्णानः जष्ट्वं किं भवति षडाननः षडाननः जष्ट्वं भवति अनन्तरं तत् अधिकं ज्ञात्वा जष्ट्वम् अनन्तरं जष्ट्व श्चुत्व सम्यक् सम्यक् श्चुत्व सम्यक् अनन्तरं किं भयङ्कर भवति तत् अधिकं ज्ञात्वा किं भवति जष्ट्वं श्चुत्वं कृत्वा पदं किं तज्ज्ञात्वा तज्ज्ञात्वा सम्यक् सम्यक् अनन्तरं भयम् अधिकं करः भयङ्करः तदपि अनुनासिकसन्धिः भगिनि अनुस्वार भयङ्करः इङ्ग् भयङ्करः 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 सम्यक् सन्धि किम् अनुनासिक अनुनासिकः परसवर्णसन्धि परसवर्णसन्धि अनुस्वारः भयङ्करः भवति किल? पदमध्ये भयङ्करः यत्र कुत्रापि अनुस्वारः अस्ति चेत् निश्चयेन परसवर्णः एव अनन्तरं धनुस् अधिकं टङ्कारः धनुष्टङ्कारः ष्टुत्वसन्धि सम्यक् अनन्तरं त्वङ्करोषि अधिकं करोषि त्वं करोषि इङ्ग् परसवर्णसन्धि परसवर्णसन्धि त्वं करोषि ङ इति आगच्छति अनन्तरं जगत् अधिकं परिषत् कार्यं विच्छेदं करणीयं परिषद् कार्यं सन्धि किं चत्वसन्धिया चर्त्वसन्धि परिषद् कार्यं चर्त्वसन्धि जगत् अधिकं गुरुः जगद्गुरुः जष्ट्वसन्धि सम्यक् जष्ट्वसन्धि मधुलिट् अधिकं डयते मधुलिट् डयते सन्धि ष्टुत्वसन्धि डकारः ष्टुत्व वा दुमङ्ग जष्ट्व किल भगिनि जष्ट्वसन्धि ओके मधुलिट् डयते षण्मुखः षष्मुखः षट्मुखः षष्लर्ந்து षट् ओके सन्धि अनुनासिकसन्धिः सम्यक् अनन्तरं हसन् अवदत् नमुडागमः हसन् प्लस् अवदत् नकारः अस्ति तस्य अनन्तरं किं भवति स्वरः अतः हसन् वदत् सुहृन्नाम सुहृत् नाम इत् सो तकार इष्टुत्व सन्धि இல்ல अनुनासिक
Yes, Anunasik. Hmm? Anunasika Sandhi, Suhrit Nama. अनुनासिक संधि अनुनासिक सुहृत् अधिकं नामः अनन्तरं तत् ज्ञात्वा Tat Nyatva. संधि नाम जस्तु सन्ति जष्ट्वा अनन्तरं श्रुत्वा सम्यक् Yes. अनन्तरं वाक्यं वदतु चिन्वति लिखन्ति सा आपणे शाटिकां चिन्वति सम्यक् वा भगिनि शत्रुप्रत्ययः अस्ति किल कार्यद्वयं भवनीयम् Chindati. Okay. Chinvati Kanya. Chinvati Artha. चिन्वति इत्युक्ते चूसिङ्ग् Choosing. Choosing. or picking up something like that Chinvati Kanya. Phalam Kadati. Correct varuma. पुष्पाणि चिन्वति रमा गीतं गायति तादृशं कार्यद्वयं भवनीयम् अस्तु वा? अनन्तरं जागरित्वा Jagaritva. जागरित्वा इत्युक्ते किम् अवेकनिङ्ग् करेक्ट् करेक्ट् सः जागरित्वा श्रुतवान् का वदति सः जागरित्वा यानं चालयति अस्तु अस्तु सम्यक् जायते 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 इत्युक्ते किम् like born like रामः इक्ष्वाकुकुले जायते so जातः जायते you say no परन्तु तत्र शत्रुप्रत्यय उपयुज्य कथं वदनीयम् इति अहं जायते न किल जायते अत्र शत्रु नास्ति किल अस्तु त्यक्त्वा अम्बा कार्यं त्यक्त्वा शिशुं पालयति सम्यक् नश्यते धर्मं न पालयति चेत् बहु सम्यक् वदतु Punyam Nashyate. अस्तु सम्यक् बहु सम्यक् धन्यवादः अत्र सन्धिं विज्ञाय पदच्छेदं कृत्वा सन्धिनाम लिखत Jnanam. अत्र ज्ञानम् Anuswara Sati. सविज्ञानमिदं वक्ष्याम्य शेषतः यज्ञात्वा नेह भूयोऽन्य ज्ञातव्यं वशिष्यते भगवद्गीतायाम् अस्ति ते अहं पूर्वरूपसन्धि प्रथमं ज्ञानम् इति अस्ति किल ज्ञानं ते तत्र किं सन्धि भवति स्वरसन्धि
ज्ञानम् अनुस्वारसन्धि अनुस्वारसन्धि प्रथम अनन्तरं ते अहम् तत्र किं भवति पूर्वरूपसन्धि पूर्वरूपसन्धि भवति सम्यक् अत्रापि अहम् अनन्तरं सविज्ञानम् अहम् अनुस्वारसन्धि अनुस्वारसन्धि सविज्ञानम् इदं तत्र सन्धि भवति वा आं भगिनि अनुस्वारसन्धि एव कुत्र विज्ञानम् इदं न न न न न मकारः भवति किल भगिनि अस्तु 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 अनन्तरं किं भवति अत्र सविज्ञानम् इति अस्ति अनन्तरम् इदम् अस्ति योजनमेव भवति तत्र सन्धि नास्ति तत्र सन्धि नास्ति इदम् अधिकं तत्र इदम् अनुस्वारसन्धि अनन्तरं वक्ष्यामि वक्ष्यामि अशेषतः वक्ष्यामि अशेषतः तत्र किं भवति यणसन्धि यण्सन्धि इकारः अकारः यण्सन्धि भवति सम्यक् अनन्तरं यज् ज्ञात्वा यत् ज्ञात्वा सन्धि चुत्वसन्धिः जष्ट्वम् अनन्तरं अनन्तरं तज् ज्ञात्वा वयं दृष्टवन्तः तादृशमेव यज् ज्ञात्वा अस्तु वा अनन्तरं नेह इति अस्ति न एह यान्त न इह सन्धि किम् अकारः इकारः गुणसन्धि नेह गुणसन्धि अनन्तरं भूयो अन्यत् पूर्वरूपम् अनन्तरं अन्यत् ज्ञातव्यम् उचुत्वसन्धि जस्त्वम् अण्डन् शुत्वं सम्यक् अनन्तरं अर्थव्यम् अवशिष्यते तत्र सन्धि नास्ति अस्तु अवगमनं सविज्ञानमिदं तत्र सन्धि नास्ति वा नास्ति एकपदम् अस्ति समस्तपदं वा समस्तपदमिति नास्ति योजनमेव भवति सविज्ञानमिदम् इति योजनमेव भवति मकारस्य इकारस्य योजनेन मि इति आगच्छति तदेव अवगमनं सर्वेषां कृते अस्तु वयं समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ तत्सत् विल् मीट् इन् द नेक्स्ट् क्लास्